व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य विचारः प्रचलति। अद्य नान्तः पादमव्यपरे अथ च अंगस्फोटायनस्य इति सूत्रद्वय विषये विचारः जायमानो वर्तते। नान्तः पादमव्यपरे इति सूत्रस्य किं तात्पर्यं तद्विषये वयं काशिका ग्रन्थदिशा पूर्वं विचार्यते। अत्र काशिकाकारः कथयति यत् एङ्गः पदान्तादति इति सूत्रात् एङ् इति पदस्य अति इति पदस्य अत्र अनुवर्तनं वर्तते। एङ्गः पदान्तादति इति सूत्रे एङ्गः इति पदं पञ्चम्यन्तं वर्तते, किन्तु अत्र एङ् प्रथमान्तम् अत्र भवति विभक्तिपरिणामात्। तेन एवं एका वार्ता अपरापि वर्तते अत्र, यत्र काशिकाकारः प्रकृत्यान्तः पादमव्यपरे इति सूत्रस्य स्वरूपं स्वीकरोति। अत्र अष्टाध्याय्यां तावत् सूत्रमिदं क्वचित् प्रकृत्यान्तः पादमव्यपरे क्वचित् अन्तः पादमव्यपरे इत्येवं रूपेण अत्र पठितमस्ति। एतद्विषये भाष्येऽपि विचारः भविष्यति। अत्र यः पाठः काशिकाकारस्य प्रकृत्यान्तः पादमव्यपरे तद्रीत्या पूर्वम् अर्थः एतस्य विचार्यते। प्रकृतिः अत्र स्वभावः, प्रकृतिरत्र स्वभावः अथवा कारणम्। प्रकृतिः इत्यनेन कारणस्यापि ज्ञानं भवति, स्वभावस्यापि ज्ञानं भवति इति काशिकाकारः वदति। प्रकृतिः स्वभावः कारणं वा अभिधीयते। अन्तः इति अव्ययपदम् तच्च अधिकरणभूतं वर्तते। अधिकरणम् अर्थं कथयति। तर्हि कथयति अन्तः नाम मध्यम, अन्तः मध्यम आचष्टे। पाद शब्देन कस्य ग्रहणं? तो पाद शब्देन अत्र ऋक्पादस्य ग्रहणं वर्तते। अर्थात् वे तत्र संहितासु ये मंत्राः सन्ति ते छन्दसि निबन्ध, तत्र छन्दसा निबद्धाः वर्तन्ते। तत्र छन्दसि तावत् केषुचित् छन्दसु पादत्रयं पादचतुष्टयं वा भवति, तस्यैव पादस्य अत्र ग्रहणं वर्तते। अतः अत्र पादशब्देन ऋक्पादस्य ग्रहणं भवति, श्लोकपादस्य ग्रहणं भवति। अत्र अव्यपरे इत्युक्तं वर्तते। अर्थात वकार यकार परः यः
अकारः तथा भूते अकारे परे यह एंग सह अत्र प्रकृति भावं न लभते इत्यर्थः। तर्हि एतस्य सूत्रस्य अर्थः कः भवति? यकार वकार भिन्ने भिन्न परे एवं वक्तुं शक्यते। वकार यकार भिन्न परेति परतः यः एङ् तस्य प्रकृति भावो भवति इति एतस्य तात्पर्यम् आयाति। अत्र स्वभावेन अवतिष्ठते कारणात्मना वा भवति इति तात्पर्यं जायते। यदा प्रकृति इति शब्दस्य स्वभावः क्रियते तदा स्वभावेन अवतिष्ठते इत्यर्थः भवति। प्रकृत्या भवति अर्थात् स्वभावेन उत्तिष्ठते इत्यर्थः। यदा प्रकृति शब्दः कारणवाची भवति अर्थात् कारणम् इत्यर्थः प्रकृति शब्दस्य इति भवन् कश्चन स्वीकरोति तर्हि तत्र करणात्मना वा भवति न विकारमापद्यते तस्य तात्पर्यम् आयाति। किन्तु तौ चेत् निमित्त कारिणौ अन्तः पादं ऋक् पाद मध्ये होता। तौ चेत् निमित्त कारिणौ अर्थात् निमित्तमपि कारी अपि कुत्र भवतः अन्तः पादम् अर्थात् ऋक् पाद मध्ये, न तु ऋक् पादस्य अन्ते न तु ऋक् पादस्य आदौ, ऋक् पादस्य मध्ये भवतु नाम इति तात्पर्यम्। यदा अत्र प्रयोगाः अत्र दत्ताः सन्ति ते अग्रे अश्वमायुञ्जन् अग्रे अश्वमायुञ्जन् इति एवं वर्तते। अश्वम् आयुञ्जति तत्र अश्वम् इति अकारः। अत्र यः अकारः स अव्यपरः अर्थात् अकारात् वकारस्य अकारस्य च परता नास्ति इति कृत्वा अत्र एङ्गः पदान्तादति इति सूत्रेण प्राप्तं पूर्वरूपं निषेध्य अत्र प्रकृतिभावः भवति। तेन अग्रे अश्वमायुञ्जन् इत्येव जायते। यन्ते अस्मिन् जवमादधुः अत्रापि ते इत्यस्मात् अस्मिन् इति अकारः सः अव्यपरः तस्मिन् परे अत्र तौ घटकस्य अत्र क्षम्यतां ते इति घटकस्य एकारस्य एङ्गः अत्र प्रकृतिभावो भवति। एवम् उपप्रयन्तो अध्वरम् अत्र ओ इति भवति। अयमपि मन्त्रस्य भागः। अत्रापि धकारपरककारः न तु यकारवकारपरककारः तस्मिन् परे उपप्रयन्तो इति ओकारस्य अत्र प्रकृतिभावो भवति। तेन उपप्रयन्तो अध्वरम्। एवं शिरो अपश्यम् इत्यपि वाक्यं वर्तते। अत्र शिरो इति ओकारः तस्य प्रकृतिभावः भवति प्रकृत्यन्तः पादमभ्यपरे इति सूत्रेण। एवं सुजाते अश्वसु नृते अध्वर्यो अद्रभिः सुतम् इत्यत्रापि तथैव बोध्यम्। एवं रूपेण प्रकृत्यन्तः पादमभ्यपरे इति विषये अत्र चिन्तितम्। अग्रे तस्य सूत्रस्य अत्र पदकृत्यस्यापि विचारो भवति। अत्र अन्तः पादम् इति किम् इति प्रश्नः। तत्र उच्यते कया मति कुत एतास एतेर्चन्ति। कया मति कुत एतास एतेर्चन्ति इत्यत्र एते अर्चन्ति इति यः भागः सः पादस्य अन्ते वर्तते न तु मध्ये। अतः एते अर्चन्ति इत्यत्र प्रकृतिभावः न भवति अनेन सूत्रेण, अपि तु एङ्गः पदान्तादति इति सूत्रेण पूर्वरूपकार्यं भवति। अव्यपरे इति किं? ते वदन् तेजोयमस्मयम् अत्रापि तथैव ते अवदन् इत्यत्र वकारपरकः अकारः। अतः अत्रापि प्रकृतिभावः न भवति। तेजो अयस्मयम् इत्यत्रापि यः अकारः सः यकारपरकः वर्तते। अतः तस्मिन् परेपि एतस्य सूत्रस्य प्रवृत्त्यभावात् अत्र उभयत्र एङ्गः पदान्तादिति इति पूर्वरूपविधाने सति ते वदन् तेजोयस्मयम् इति
प्रयोगो सिद्ध्यतः एङ् इति किम् अर्थात् एङ् इत्यस्य अनुवृत्तिरत्र कथं भवति तद्विषये अत्र अन्वग्निरुषसामग्रमस्यत तो अनु अग्नि अत्र अनु इत्यत्र उकारः वर्तते अत्रापि एङ् ग्रहण सामर्थ्यात् अत्र यण् क्षम्यतां तत्र प्रकृतिभावः न भवति अपि तु यण् भवति तेन अन्वग्निः इति जायते अग्रे तावत् यथा अस्माभिः पूर्वं विचारः कृतः आसीत् यत् एतस्य सूत्रस्य पाठद्वयं लभ्यते केचित् इदं सूत्रं नन्तः पादमभ्युपरि इति पठन्ति जय श्री राम ते संहितायाम् इह यदुच्यते तस्य सर्वस्य प्रतिषेधं वर्णयन्ति तस्य कार्यं संहितायाम् अर्थात् संहिताम् इत्यस्य अधिकारे यदुच्यते यत्किमपि उच्यते उच्यते इत्यर्थात् यस्य कस्यापि येन केनापि सूत्रेण कार्यविशेषस्य प्राप्तिर्भवति तत्सर्वमपि कार्यं निषिध्यते अनेन सूत्रेण इति तस्य तात्पर्यम् आयाति तत्सर्वस्य प्रतिषेधं वर्णयन्ति इति एवं रूपेण काशिकाकारः एतत् सूत्रम् अत्र व्याख्यातवान् पश्यामस्तावत् वयं भाष्यग्रन्थं भाष्यकारः एतद् विषये किं कथयति भाष्यकारः अत्र प्रथममेव प्रश्नं विदधाति नान्तः पादमभ्युपरि यत् सूत्रं वर्तते तत् कस्य प्रतिषेधं विदधाति कस्यायं प्रतिषेधः तदा उच्यते नान्तः पादमिति सर्वप्रतिषेधः अर्थात् पादमध्ये यस्य स्वरूपं वर्तते तस्य यस्य कस्यापि कार्यस्य सन्धिविषयकस्य प्राप्तिर्भवति तत्सर्वं प्रतिषिध्यते इत्यर्थः इति तात्पर्यम् आयाति जय श्री राम जय श्री राम नान्तः पादमिति सर्वस्य अयं प्रतिषेधः नान्तः पादम् इति नान्तः पादम् अर्थात् अन्तः पादं पादमध्ये सर्वस्य अयं प्रतिषेधः अर्थात् नान्तः पादमभ्युपरि इति सूत्रं सर्वस्य प्रतिषेधकः भवति कथम् अचीति वर्तते जय श्री राम यतोहि एतेषु सर्वेषु सूत्रेषु युकेणिच् इति सूत्रात् पूर्वम् अच् इति पदस्य अनुवृत्तिर्जायते तो अचीति वर्तते अच् यत् प्राप्नोति तस्य प्रतिषेधः अचि यत् प्राप्नोति अर्थात् यत अजव्यवहिर्पूर्वत्व विशिष्टस्य यस्य कस्यापि स्थाने यत्किमपि प्राप्नोति तत्सर्वं प्रतिषिध्यते इत्यर्थः कुत्र पादमध्ये ऋक्पादमध्ये इत्यर्थः एवम् एतस्य अर्थः भवति अत्र कैयटः अपि कथयति यदि एङः पदान्तादित् इति प्राप्तस्य पूर्वैकादेशस्य प्रतिषेधः तदा अयवौ प्राप्नुतः अर्थात् अत्र एङः पदान्तात् इत्यस्य प्रतिषेधः भवति चेत् तर्हि अत्र एचोयवायावः इति सूत्रेण अय आदेशस्य अव आदेशस्य प्राप्तिर्भविष्यति तद्विषये कथयति यत् सर्वस्य प्रतिषेधः न केवलम् एकस्य एङः पदान्तादित् इत्यस्य प्रतिषेधः अपि तु यद् यत् प्राप्नोति सर्वस्य प्रतिषेधः भवति इत्यर्थः अग्रे तावत् अत्र कैयटः कथयति सर्वप्रतिषेधः इत्यस्य किं तात्पर्यं विशेषम् अनपेक्ष प्रतिषेध विधानात् अर्थात् एतस्य सूत्रस्यैव प्रतिषेधः इति नोचते तत्र न वक्ति किन्तु सामान्य रूपेण कथयति सर्वस्य प्रतिषेधः तेन विशेषम् अनपेक्ष प्रतिषेध विधानात् यत् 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 किमपि प्राप्नोति तत्सर्वं प्रतिषिध्यते इत्यर्थः एतत्तु पूर्वं तत्र काशिका व्याख्यानवासरे कथितं यत् तत्र ऋक्पादमध्ये एव अयं प्रतिषेधः प्रवर्तते न तु सर्वत्र इत्यर्थः अतएव सुजाते अश्वसूनते इत्यादिषु तस्य प्रवृत्तिर्भवति तत्र अय आदेशः अव आदेशः न भवति इत्यर्थः प्रतिषेधः सर्वस्य प्रतिषेधः अग्रे तावत् वार्तिककारः कथयति नान्तः पादमिति सर्वप्रतिषेधश्चेत् अतिप्रसङ्गः
नान्तः पादमिति यद्वाक्यं चेत् सर्वस्य प्रतिषेधं विदधाति तर्हि इष्टिसिद्धिस्तु स्यात्। तत्र अनिष्टप्रयोगेऽपि एतस्य प्रवृत्तिर्भवितुमर्हति इत्येव अतिप्रसङ्गः इत्यर्थः। लक्ष्ये सति अलक्ष्यवृत्तित्वम्। तो नान्तः पादमिति सर्वप्रतिषेधः चेत् अतिप्रसङ्गः भवति। कुत्र अतिप्रसङ्गः? इहापि प्राप्नोति अन्वग्निरुषसामग्रमख्यत् प्रत्यग्निरुषसामग्रमख्यत् इति अत्र ऋक्मन्त्रः वर्तते। अत्र अन्वग्निः प्रत्यग्निः इति पादमध्यस्थम् उदाहरणं वर्तते। अनु अग्नि प्रति अग्नि इत्यवस्थायाम् अग्निघटकस्य अकारस्य अचि परे अकारे अचि परे अत्र अनुघटकः यः उकारः प्रतिघटकः यः उकारः तत्र यणादेशे सति अन्वग्निः प्रत्यग्निः इति सिद्ध्यति। किन्तु अत्र अनेन सूत्रेण यणकार्यस्यापि निषेधः स्यात्। तेन अत्र अनु अग्निरुखसामग्रमन्यत मख्यत प्रत्यग्निरुखसामग्रमख्यत एवं रूपेण तस्य प्रयोगः स्यात्। अतः अत्र यणादेशस्य बाधः न भवेत् इति कृत्वा कश्चन तादृशः प्रयत्नः करणीयः इति तत्र विचारः आयाति। तद्विषये भाष्यकारः वदति अयि भो अत्र अचि इति न अनुवर्तते। तर्हि कस्य अनुवृत्तिर्भवति? अति इत्यस्य अनुवृत्तिर्भवति। अर्थात् एङ्गः पदान्तादति इति सूत्रात् अति इत्यस्य अनुवर्तनं भवति। तेन ह्रस्वे अकारे परे अपि च ह्रस्वः अकारः कीदृशः स्यात्? तत्र अव्यपरे इति विशेषणं भवति। अर्थात् तत्र तस्मात् अकारात् परः यकारो वा वकारो वा न भवेत् इत्यर्थः। तो अकाराश्रयं यत् प्राप्नोति तस्य प्रतिषेधः एवं जायते। तत्र अकारे एव निमित्तं यस्य तस्य प्रतिषेधः भवति। यणादेशस्तु अजमात्र निमित्तकः भवति। अतः अत्र यणः प्रतिषेधः न भवति। फलतः अन्वग्निः प्रत्यग्निः इत्यत्र यः अत्र तत्र अतिव्याप्तिदोषः दत्तः तस्य परिहारः भवति इत्यर्थः। तदा उच्यते अकाराश्रम इति चेत् उत्ववचनम्। भवान् कथयति अकाराश्रम यत् प्राप्नोति तस्य सर्वस्य प्रतिषेधः भवति। तर्हि अकाराश्रयं चेत् उत्तस्यापि प्रसङ्गः भवति, तस्यापि प्रतिषेधः प्राप्नुयात्। कुत्र उत्तस्य प्रसङ्गः? यथा कालो शवः शतधारोऽयं मणिः। अत्र कालो अश्वः इत्यवरूपेण वर्तते। एवं शतधारो अयं मणिः। अत्र एङ्गः पदान्तादति इत्यनेन अत्र पूर्वरूपकार्यं प्राप्नोति। किन्तु अत्र उत्तस्य प्रतिषेधः अर्थात् अतोरोरप्लुतादप्लुते इति सूत्रेण अत्र उकारः स्यात्। अत्र उकारस्य स्थितिः भवेत्। अत्र अर्थात् कालः अश्वः एव रूपेण कालशब्दात् यः कालसु इत्यवस्थायां सकारस्य ऋत्वे उत्ते गुणे कालो अश्वः इति भवति। तेन अत्र उत्तस्य प्राप्तिर्भवति। अत्र एवं शतधारः इत्यत्र शतधारसा इत्यवस्थायामपि ऋत्वे उत्वे गुणे च कृते शतधारो अयमणि इति भवति। तद्विषये उच्यते अकाराश्रम इति चेत् उत्तम वक्तव्यम्। अर्थात् उत्तस्य अत्र प्रतिषेधः स्यात्। उत्तम वक्तव्यं नाम उत्तस्य प्रतिषेधः स्यात्। यतोहि उत्तम यद् भवति तत्र तदपि आकाराश्रयम् अर्थात् अप्लुते अतिपरे तस्य उत्तम कार्यं भवति। तस्यापि प्रतिषेधः भवति करणीयः। तदा उच्यते अयवोः प्रतिषेधश्च। अयवोः प्रतिषेधो वक्तव्यः। अयो नाम इत्यर्थः अर्थात् अय अव अर्थात् एचो यवायावः इति सूत्रेण यत् प्राप्यते तस्यापि निषेधः करणीयः।
पुत्र सुजाते अश्वसूनृते अध्वर्यो अद्रभिस्सुतं शुक्रन्ते अन्यत्। अत्र सुजाते अश्वसूनृते इत्यत्र अकारे परे सुजाते इति एकारस्य स्थाने अय आदेशस्य प्राप्तिः। अध्वर्यो अद्रभिस्सुतम् इत्यत्र ओकारस्य स्थाने अवादेशस्य प्राप्तिः। शुक्रन्ते अन्यत् इत्यत्रापि येजो यवः इति सूत्रेण अयादेशस्य प्राप्तिः। तो एतेषां तत्र प्रयोगाणां मध्ये यः एकारः ओकारः अकारे परे वर्तते तस्य स्थाने एकारस्य स्थाने अय आदेशः, ओकारस्य स्थाने अवादेशः अत्र प्राप्तः स्यात् तस्य निषेधः करणीयः इत्यर्थः। अत्र दोषद्वयस्य निराकरणाय अत्र दोषद्वयं किम्? एकः दोषः भवति उत्वदोषः। उत्वदोषस्य निषेधः प्राप्तः कालो अश्वः श्रद्धारो अश्वः इत्यत्र। अयादेशस्य अवादेशस्य चापि निषेधः प्राप्तः वर्तते सुजाते अश्वसूनृते अध्वर्यो अद्रभिः इत्यादि स्थलेषु। अनयोः दोषयोः परिहारार्थम् अत्र भाष्यकारः कथयति एङ् प्रकरणात् सिद्धम्। अर्थात् एङ्गः पदान्तादति इति सूत्रात् अत्र एङ् इति पदस्यापि अनुवृत्तिः क्रियते, तेन न कश्चन दोषः। अत्र कालो अश्व इत्यत्र कालस अश्वः शतधारः अयमणि शतधार स अयमणि इति तस्य छेदः भवति। अतः अत्र उकारस्य तु प्राप्तिरेव नास्ति, उकारस्य निषेधः एव न स्यात्, यतोहि उकार विषये अत्र चिन्तनं वर्तते। अथ च सुजाते अश्वसूनृते अध्वर्ये अत्र एतद्विषये तत्र सनिषेधः अस्माकं कृते तत्र आवश्यकः एव वर्तते, भवतूनां सह निषेधः। एङ्गः अति इति वर्तते। एङ्गः इति अर्थात् एङ् प्रकृतिभावं लभते अतिपरे इत्यर्थः। तो एङ्गः अति यत् प्राप्नोति तस्य प्रतिषेधः, अर्थात् एङ्गः इत्यस्मात् अतिपरे पूर्वपरे स्थाने यत् प्राप्नोति तस्य प्रतिषेधः वक्तुवर्ण्ये कथनीयः। तद्विषये पुनः वार्तिककारः कथयति एङ् प्रकरणात् सिद्धमिति चेत् उत्तप्रतिषेधः। एङ् प्रकरणात् सिद्धमिति चेत् उत्तस्य प्रतिषेधो वक्तव्यः। अत्रापि उत्तस्य प्रतिषेधः करणीयः। कुत्र? अग्नेरत्र वायोरत्र। अत्र अग्नेः इति वायोः इति पञ्चम्यन्तं षष्ठ्यन्तं वा पदम्। तत्र अग्नेरत्र वायोरत्र इत्यत्र यः रेफः अत्र वर्तते अग्नेर अत्र वायोर अत्र इत्यत्र अतोरोरप्लुतादप्लुते इति सूत्रेण अत्रापि एङ्गः इत्यस्य अनुवृत्तेः सत्त्वात् एङ्गः परस्य रुः तत्र उकारेत् संज्ञा विशिष्टस्य रेफस्य उत्वं प्राप्नोति इति अत्र वक्तव्यं भवति। तदा किं करणीयम्? उच्यते पुनः एङ् ग्रहणात् सिद्धम्। पुनः अत्र एङ् ग्रहणं करणीयम्। पुनः एङ् ग्रहणं करणीयं नाम यत्र एङ्गः परः एव यदा भवति तद्विषये अत्र एतत् कार्यं करणीयम् इत्यर्थः। तदा भाष्यकारः कथयति भवतु नाम तर्हि पुनः एङ् ग्रहणं करणीयं वा तत्तर्हि वक्तव्यं। भाष्यकारः समाधाति न वक्तव्यं, प्रकृतम् अनुवर्तते। अर्थात् अत्र प्रकरणपाप्तं यत् एङ् ग्रहणम् एङ्गः पदान्तात् इति सूत्रे वर्तते तस्य अत्र ग्रहणं भवति। पृथक्तया अत्र एङ् ग्रहणस्य आवश्यकता नास्ति इत्यर्थः। ननु चोक्तम् एङ् प्रकरणात् सिद्धमिति चेत् उत्तस्य प्रतिषेधः कथनीयः, उत्तस्य प्रतिषेधः स्यात् इति भवता पूर्वं प्रतिपादितं। तदा उच्यते अयं दोषः न भवति। कथमिति? पदान्ताभिसम्बद्धम् एङ् ग्रहणम् अनुवर्तते। केवलम् एङ् ग्रहणं न भवति, पदान्ताभिसम्बद्धम् एङ्, पदान्ताभिसम्बद्धं यत् एङ् भवति तस्य अत्र ग्रहणं वर्तते। तादृश एङ् कुत्र वर्तते?
एङ्गः पदान्तात् इति सूत्रेण तस्यैव अत्र ग्रहणं भवति। तेन एङ्गः पदान्तात् परः यः रुः तस्य अत्र परः यः रुः अस्ति, न चैङ्गः पदान्तात् परः उ अस्ति। अर्थात् हरेः इत्यत्र अग्नेरत्र वायुरत्र अत्र यः ओकारः वायुः इत्यत्र सः पदान्तः एङ् नास्ति। कथं पदान्तः नास्ति? यतो हि अत्र वायु ङस् अग्नि ङस् इत्यवस्थायां यदा अत्र संज्ञायां जातायां गुणः भवति, अनन्तरं गसिङस्य पूर्वरूपकार्यं भवति, तदा अत्र अग्नेस् वायोस् इति स्वरूपं भवति। तर्हि पदान्तम् अत्र सकारे वर्तते, न तु एकारे ओकारे वा। फलतः अत्र पदान्तत्वम् एकारे ओकारे च नास्ति इति कृत्वा अत्र पदान्तात् एङ्गः परः उः न भवति इति कृत्वा अत्र तस्य उत्वकार्यस्य प्रवृत्तिरेव न जायते, अतः तत्र निषेधस्य आपत्तिरपि न भवति इत्यर्थः। अत्र एतद्विषये नागेशस्य किञ्चित् कथनम् अतीव शोभनं वर्तते, तद्विषये भी अस्माभिः विचारणीयमस्ति। एवञ्च मण्डूकानुवृत्तिरिति भावः, अर्थात् एङ्गः पदान्तादति पदान्तात् एङ्गः अति, अर्थात् सम्पूर्णं सूत्रम् अत्र अनुवर्तते एङ्गः पदान्तादति। तो एवं कथं भवति? यतोहि मध्ये अनेकानि सूत्राणि सन्ति, तर्हि अत्र अनुवृत्तिः कथं स्यात् तद्विषये उच्यते। मण्डूकाप्लुति न्यायेन अत्र अनुवृत्तिर्भवति। सेः सयौ इत्यादौ तत्र दोषः न भवति। अत्र सौ अपि पदम् इति पक्षस्य अनाश्रयणात् इत्यर्थः। अत्र अथवा इत्यादिनः पुनः नागेशः कथयति यद्वा तेषाम् अनभिधानमेव, अर्थात् एवं भूतानां शब्दानाम् अनभिधानादेव अत्र कार्यं न प्रवर्तते इत्यर्थः। अतः सौ इति बोध्यम्। प्रकृत्यान्तः इति पाठे तु नायं विचारः, यतोहि पाठद्वयं यथा तत्र काशिका ग्रन्थविषये अस्माभिः उक्तम् आसीत्, अत्र नागेशः अपि कथयति अत्र नान्तः पादमभ्यपरे अयमपि पाठः, प्रकृत्यन्तः पादमभ्यपरे इत्यपि पाठः वर्तते। तो एते ये विचाराः पूर्वम् अस्माभिः विहिताः, ते सर्वेपि विचाराः नान्तः पादमभ्यपरे इति पाठम् अङ्गीकृत्यैव विहिताः वर्तन्ते। किन्तु यदा प्रकृत्यान्तः पादमभ्यपरे इति पाठः अस्माभिः स्वीक्रियते, तर्हि अयं विचारः न भवितुमर्हति। यतोहि तत्र प्रकृतिशब्दः स्वभावे कारणे वा वर्तते। एङ्गः इत्यस्य च प्रथमया विपरिणामः अत्र भवति। यद्यपि नान्तः इति पाठेपि आनन्तर्यात् पूर्वरूपस्यैव निषेधः भ्रष्टावसरन्यायश्च अयादीनामपि तत्र अभावः इति युगोगुणवृद्धि इति सूत्रे भाष्यकारेण प्रतिपादितं, तथापि तौसत् इत्याद्यनुप्रवृत्त्या भ्रष्टावसरन्यायस्य शास्त्रे तत्र नाङ्गीकारः इत्याशयेन अत्र बाध्यसामान्यचिन्तया सर्वनिषेधः प्रतिपादितः भाष्यकारेण इति बोध्यम्। एवं रूपेण भूयान् विचारः अत्र भाष्यकारेण कैयटेन उद्योतकारेण च विहितः। अग्रे तावत् सूत्रं वर्तते, यद्यपि मध्ये तु अनेकानि सूत्राणि सन्ति, किन्तु भाष्यग्रन्थः अवङ्गस्फोटायनस्य सूत्रे वर्तते। अतः तत्सूत्रविषये वयं विचारयामः। अत्र काशिकाग्रन्थे अवङ्गस्फोटायनस्य सूत्रे यद् विचारितं तत्पूर्वमुच्यते। अत्र काशिकाकारः कथयति यतोहि एङ्गः पदान्तादति इति सूत्रात् अति इति पदस्य अनुवृत्तिः प्रायः
पश्चात् वर्तिषु सूत्रेषु अत्र दृश्यते। अत्र काशिकाकारः कथयति अवङ्गस्फोटायनस्य सूत्रे अति इति ग्रहणस्य निवृत्तिर्भवति, अर्थात् तत्र अनुवृत्तिर्न क्रियते, अपितु अचि इत्यस्य अनुवृत्तिर्भवति। अचि इति पदम् अनुवर्तमानं वर्तते युगणिति सूत्रात्, तो अचि इत्येतत् पुनः अनुवर्तते एव। कथम् अनुवर्तते? मण्डूकप्लुति न्यायेन। अचि परतः गोः स्फोटायनस्य आचार्यस्य मतेन अवगादेशः भवति इति सूत्रार्थः। यदा अत्र गवाग्रं गोग्रं गवाजिनं गोजिनं गवोदनं गवौदनं गवोष्ट्रं गबुष्ट्रम् इति अत्र एते प्रयोगाः दत्ताः सन्ति। तो गो अग्रम इत्यत्र अत्र पदान्त गो शब्दः वर्तते गो इति, तस्मात् ह्रस्व आकारः परः वर्तते, अग्रम घटकः आकारः। अत्र अनेन सूत्रेण अवगादेशे अत्र गवाग्रम इति भवति। यदा एतत् सूत्रं विकल्पेन प्रवर्तते, यतो हि स्फोटायनस्य आचार्यस्य मतेन तु भवति अवगादेशः, पाणिनिमते न भवति इति कृत्वा पाणिनिमते गोग्रम इत्येव रूपं, स्फोटायनमते गवाग्रम इति रूपम् इति, अतः तत्र मतान्तरेण प्रयोगद्वयम्। एवं गो अजिनम्, गो अजिनम् इत्यत्र गो शब्दः पदान्तः भवति, अत्रापि अवगादेशः गो अजिनम् इति जायते। अत्र तत्र मतान्तरेण गोजिनम् इति भवति, एङ्गः पदान्त इति पूर्वरूपे सति। अत्र गो ओदनम् इत्यत्र कार्यद्वयं भवति। यदा अवगादेशः तदा गवौदनम् इति रूपं जायते। गव इति अवङ् इत्यत्र गकारस्य केवलं संज्ञा भवति, अव इति वकार घटकस्य अकारस्य संज्ञा न भवति। कथं न भवति? तस्य अननुनासिकत्वात्, अनुनासिकत्वभावात् इत्यर्थः। तेन गवौदनं भवति इति रूपं जायते। यदा अत्र अवगादेशः न भवति तदा एचो एवाव इति सूत्रेण अवादेशे गवोदनम् इति रूपं जायते। एवं गवोष्ट्रं गवुष्ट्रम् इति। अत्र गो उष्ट्रम् इत्यवस्थायाम् अत्र गो घटकस्य ओकारस्थाने यदा अवगादेशः भवति तर्हि गवोष्ट्रम् इति भवति। यदा अवगादेशः न भवति तर्हि एचो एवाव इति सूत्रेण अवादेशे गवुष्ट्रम् इति जायते। अत्र अपरोपि विचारः एतस्मिन् सूत्रे वर्तते। आद्युदात्तश्चायम् आदेशः निपात्यते, अर्थात् यः अवङ् आदेशः भवति तद्घटकः यः अवङ् इत्यत्र अकारः, आदिघटकः आदिः अकारः, सः उदात्तः भवति। अतः अयम् आदेशः आद्युदात्तः निपात्यते। सनिपातनस्वरः बहुव्रीहौ प्रकृतिस्वर विधाने भवति। तो सनिपातस्वरः कदा श्रूयते इत्येतद् विषये उच्यते। यतो हि अत्र गोः अग्रम इति रूपेण यदा षष्ठी समासः तदा तु समासस्य इति सूत्रेण अन्तोदात्तता भवति। तर्हि अत्र अवघटकस्य तत्र अवङ् इत्यत्र यः अव इति आकारः तस्य उदात्तता न श्रूयते। किन्तु यदा बहुव्रीहि समासः क्रियते तदा बहुव्रीहो प्रकृत्याः पूर्वपदम् इति सूत्रेण पूर्वपदस्य उदात्तता अवशिष्यते। अन्ये स्वराः तावत् तत्र अनुदात्ताः भवन्ति। तत्र तेन अत्र तस्य श्रवणं भवति। कुत्र एवं भूतं स्वरूपम् आयाति? यथा गावः अग्रम अस्य, गावः अग्रम अस्य एवं रूपेण बहुव्रीहि समासः क्रियते। तदा गो अग्र इत्यवस्थायाम् अवगादेशे सति अत्र पूर्वपदं गो इति तद्घाटकः एव अवङ् इति भवति। अतः अत्र अवङ् इत्यत्र यः अकारः स एव उदात्तत्वेन श्रूयते। तो गवाग्रह इत्यत्र ग घटकः अकारः एव उदात्तत्वेन श्रूयते। अन्ये स्वराः तव अनुदात्तं पदमेव कृते सूत्रेण अनुदात्ताः भवन्ति इति रूपेण बोध्यम्।
अन्यत्र तु समासान्तो दातत्वेनीति तत्र बाध्यते इति पूर्वम् अस्माभिः उक्तमासीत्। स्फोटायन ग्रहणं किमर्थं कृतं वर्तते? तदा प्रायः सर्वेपि जनाः एवं कथयिष्यन्ति, स्फोटायन ग्रहणं तत्र वैकल्पिक प्रवृत्तिबोधनार्थं वर्तते इति सर्वे कथयिष्यन्ति। किन्तु काशिकाकारः कथयति अत्र स्फोटायन ग्रहणम् अत्र वैकल्पिक प्रवृत्तिबोधनाय नोक्तं वर्तते। तर्हि किमर्थं वर्तते? तदा उच्यते अत्र स्फोटायन ग्रहणं पूजार्थं वर्तते। तर्हि पूजनार्थं चेत् स्फोटग्रहणं वर्तते, स्फोटायन ग्रहणं वर्तते, तर्हि यत् वैकल्पिक विधानस्य स्वरूपं दर्शितं तस्य ज्ञानं कथं स्यात् इति प्रश्नः उदेति। तदा उच्यते अत्र वाछन्दस् इत्यस्मात् सूत्रात् वा इत्यनुवर्तते, तद्विषये उक्ते विभाषा इत्येव वर्तते इत्यर्थः। अर्थात् विभाषा बोधकं यत् पदं तदनुवर्तते। विभाषा बोधकानि कानि च तानि पदानि भवन्ति, अन्यतरस्यामीति, वा इति, विभाषा इति, एतानि पदानि सन्ति। अत्र वा इति अनुवर्तते वाच्छन्दस् इत्यस्मात्। समाद्धेतोः अत्र वैकल्पिकी प्रवृत्ति भवति विभाषार्थक वा इति शब्दस्य अनुवृत्तेः सत्त्वात्। स्फोटायन ग्रहणम् अत्र विभाषा बोधकं नास्ति इत्यर्थः। तेन स्फोटायन ग्रहणं पूजार्थम्, अर्थात् आचार्याः तत्र स्फोटनाः एतेपि इत्थं स्वीकुर्वन्ति इति तात्पर्यं वर्तते। तेषां मतस्य अत्र श्रेष्ठत्वबोधना एव स्फोटायन ग्रहणम् अत्र कृतं वर्तते। एषा च विभाषा व्यवस्थित विभाषा वर्तते, व्यवस्थिता एषा विभाषा। तेन गवाक्ष इत्यत्र नित्यम् अवं भवति, वैकल्पिकी प्रवृत्तिः तत्र अत्र विषये कल्पनीयमस्ति। भाष्यदृष्ट्या वयं पूर्वं विचारयामः। भाष्यकारः कथं विचारयति अत्र भाष्यकारः कथयति गोरग्वचनं गवाग्रे स्वरसिद्ध्यर्थम्। गोः अग्वचनम् अर्थात् अवङ्वचनम्। यतोहि अत्र गोरग्वचनं गवाग्रे स्वरसिद्ध्यर्थं, गोरग् वक्तव्यः अर्थात् गो रक् इति कथनीयं, गोः अक् इति कथनीयम्। अक् इति कथने किं स्यात्? एचोऽवैतेन अवादेशे सति गवक् इति रूपं स्यात्, तेन गवाग्रे इति रूपं भवति। गवक् इत्यत्र केवलम् आयो अवशिष्यते, ककारस्य संज्ञा लोपः स्यात्। तो गोरग् वक्तव्यः। किं प्रयोजनं? गवाग्रे स्वरसिद्ध्यर्थम्, गवाग्रे स्वरसिद्ध्यर्थम् एतद् वक्तव्यम् इत्यर्थः। किं प्रयोजनं? गवाग्रे स्वरसिद्ध्यर्थं, गवाग्रे स्वरसिद्धिर्यथा स्यात् गवाग्रम् इत्यत्र सुरक्यो। यतोहि अत्र अक् इति कृते सति किति इत्यनेन स्वर विधानम् अत्र स्यात्। एतद् विषये अत्र कथयति तावत् कैयटः कथयति अव्युत्पत्तिपक्षे गो शब्दः फिषोऽन्तोदात्तः इति सूत्रेण अन्तोदात्तः भवति इति ओकारस्य अन्तोदात्तस्य स्थाने यदा अवङ् भवन् न अन्तोदात्तः प्राप्नोति इति अग्विधेयः, स च आगमाः अनुदात्तः इत्यनुदात्तः भवति। तेन च ओकारस्य पदान्ततायाः विघातात् पूर्वैकादेशाभाव एव अवादेशः भवति इत्यर्थः। तत्र उच्यते कैयटेन स च आगमाः अनुदात्तः, यः आगमः भवति स अनुदात्तः भवति। तेन च ओकारस्य पदान्ततायाः विघातात्, ओकारस्य पदान्ततायाः विघातः भवति।
तेन पूर्वैकादेशा भाव एव अवादेशः। अर्थात् तत्र यः एकादेशः अत्र भवति तत्र पूर्वैकादेशा भाव एव अवादेशः। तेन गवाग्रम इत्यत्र बहुव्रीहि स्वीक्रियते। पूर्वपद प्रकृतिस्वरेण सह आद्युदात्तः भवति तत्पुरुषो इति समासान्तो उदात्तत्वेन भाव्यम् इति पूर्वम् उक्तमासीत्। अग्रे तावत् तत्र भाष्यकारः पुनः अपि विचार्यते तद्विषये। अवगादेशे तु स्वरे दोषः। यदा अक् इति भवति तदा तत्र दोषः न भवति। यतो हि तद्विषये नागेशः कथयति यत् गोशब्दीयः शब्दीय अन्तोदात्तत्वस्थित्या गवाग्रम इत्यत्र समुदाये आदिदात्तत्वं भवति। समासान्तत्वे दात्वे तु अनुदात्तस्यैव ओकारस्य अनुदात्त एव अवगादेशः स्यात् अवादेशश्च न विशेषः इति तात्पर्यम्। अर्थात् अवगादेशे कृते तत्र अनुदात्तः स्यात्। कथम्? ओकारः अनुदात्तः, अतः तस्य स्थानेपि यः अवगादेशः सोऽपि अनुदात्तः स्यात्। अवादेशस्य कृते तत्र तथा न भवति इति तात्पर्यं वर्तते। अवगादेशे तु स्वरदोषः, अवगादेशे हि स्वरे दोषः स्यात्। अन्तोदात्तस्य आन्तर्यतः अन्तोदात्तः आदेशः प्रसज्येत इति तात्पर्यम्। प्रश्नः भवति कथं पुनः अयम् अन्तोदात्तः यत् एकाच्? यतो हि गो इत्यत्र तु एकः एव च बहु वर्तते ओकारः इति। अन्तोदात्तता तु तदा आयाति यदा तत्र अनेके अचः स्युः, द्वौ वा अचौ स्तः। अत्र तु किमस्ति? केवलम् एकः एव अच वर्तते। तर्हि कथम् अत्र अन्तोदात्तता भवितुमर्हति इति प्रश्नः जायते। उच्यते व्यविदेशवद्भावेन। अत्र व्यविदेशवद्भावेन एकः एव अच अन्तोदात्तः भवति। यथा देवदत्तस्य एकः एव पुत्रः, स एव ज्येष्ठः, स एव कनिष्ठः, स एव मध्यमः। अत्र एकः एव च, स एव आदिः, स एव अन्तः, स एव मध्यः इति कृत्वा अत्र तस्य स्वीकारः भवति अन्तोदात्तत्वेन इति न कश्चन दोषः। यथैव तर्हि व्यविदेशभावेन अन्तोदात्तः एवमेव आद्युदात्तोऽपि स्यात्। तत्र आन्तर्यतः आद्युदात्तस्य आद्युदात्तः आदेशः प्रसज्येत स्वरदोषः एव न स्यात्। उच्यते सत्यमेव एतत्। अर्थात् भवतः कथनं सत्यं वर्तते। न तु इदं लक्षणमस्ति प्रातिपदिकस्य आदिः उदात्तः भवति। यतो हि फिषोऽन्तो दात्तः इति यत् सूत्रं वर्तते सः कथयति फिषः प्रातिपदिकस्य अन्तः अन्त्यावयवः अच् उदात्तः भवति तस्य अर्थः। एवं नास्ति प्रातिपदिकस्य यः आद्यवयवः अच् तस्य स्थाने सः उदात्तः भवति इति अर्थः नास्ति। यादृशं सूत्रं तादृशमेव स्वरं तादृशः एव स्वरोऽपि कल्पनीयः। अत्र भिषोऽन्तोदात्त इति सूत्रं प्रातिपदिकस्य अन्तस्य अचः स्थाने उदात्तत्वं विदधाति, न तु आदेः उदात्तत्वं विदधाति इति कृत्वा प्रातिपदिकस्य अन्तः उदात्तः भवति, न तु आदिः उदात्तः भवति। सोऽसौ लक्षणेन अन्तोदात्तः तत्र अन्तर्यतः अन्तोदात्तस्य अन्तोदात्तः एव तत्र आदेशः प्रसज्येत। प्रश्नः भवति यदि पुनः गमेर् डो विधीयेत। अत्र यतो हि तत्र अभ्युत्पन्न पक्षे अयं दोषः अत्र उपादितः। किन्तु यदा गम धातु गमेर् डो इति सूत्रेण डो प्रत्यये कृते सति गो इति शब्दः निष्पद्यते। अत्र गम धातुः यद्यपि धातुस्वरेण उदात्तः भवति, किन्तु यदा डो इति प्रत्ययः अद्युदात्तः इति कृत्वा अत्र डो इति प्रत्ययः उदात्तः भवति। तेन गो इति उदात्तः स्वयमेव वर्तते। फलतः अत्र किं कृतं भविष्यति इति प्रश्नः। कः स्वरः अत्र स्यात् इति तात्पर्यम्। भाष्यकारः कथयति प्रत्ययाद्युदात्तत्वे कृते आन्तर्यतः आद्युदात्तस्य आद्युदात्तः एव आदेशः भविष्यति। अर्थात् यदा गम धातोः व्युत्पत्तिपक्षे अयं विचारः, पूर्वः यः विचारः सः अव्युत्पत्तिपक्षे गो इति शब्दः, न कश्चन प्रत्ययः न च काचन प्रकृतिः, केवलं गो इति शब्दः एव अव्युत्पन्नः इति उच्यते। तद्
दृष्ट्या सह विचारः पूर्वमासीत् अधुना तु व्युत्पत्तिपक्षे विचारः गम धातुः कश्चन वर्तते तस्मात् डो इति प्रत्ययः वर्तते अत्र प्रत्ययस्वरेण गो इति शब्दः उदात्तः भवति अर्थात् आद्युदात्तः भवति इत्यर्थः। तो प्रत्यय से आद्युदत्ते कृते आन्तर्यतः अत्र यः अवङ् स्यात् सोऽपि आद्युदत्तः एव स्यात् आद्युदत्तस्य आद्युदात्तः एव आदेशः भवति इति नियमः। प्रश्नः भवति कथम् अयम् आद्युदात्तः यत् एकाच् यदा एकाच् कथम् आद्युदात्तः स्यात् तदा उच्यते व्यवदेशवद्भावेन। यथैव तर्हि व्यवदेशवद्भावेन आद्युदात्तः एव अन्तोदात्तोऽपि स्यात् तत्र आन्तर्यतः अन्तोदात्तस्य अन्तोदात्तः आदेशः प्रसज्येत् सत्यमेतत् न तु इदं लक्षणमस्ति प्रत्ययस्य अन्तः उदात्तः भवति अपि तु एतदेव लक्षणं वर्तते प्रत्ययस्य आदिः उदात्तः भवति। किं इदं पुनरस्ति प्रत्ययस्य आदिः उदात्तः भवति तो सोऽसौ लक्षणेन आद्युदात्तः एवं लक्षणेन सूत्रेण अत्र आद्युदात्तः भवति तत्र आन्तर्यतः आद्युदात्तस्य स्थाने आद्युदात्तः एव आदेशः भविष्यति अन्तोदात्तः न भविष्यति इत्युक्तवान् भाष्यकारः। अग्रे तावत् अपरोऽपि विचारः वर्तते एतदपि आदेशो नास्ति अर्थात् यथा भवता अत्र व्युत्पत्तिपक्षे अव्युत्पत्तिपक्षे च समाधानं दत्तं तत्र एवमपि आदेशे नास्ति। कथम् आदेशस्य आदिः उदात्तः भवति आदेशः यः अवङ् वर्तते तस्य आदिः उदात्तः वर्तते उदात्तो भवति। कथम् आदिः उदात्तो भवति प्रकृतितः अनेन स्वरो लभ्यः अर्थात् अवं प्रकृत्यैव आद्युदात्तः वर्तते। प्रकृतिश्चास्ति यथैव आद्युदात्ता एवं अन्तोदात्तापि स्यात् यथा प्रकृतिः अस्य यथैव आद्युदात्ता एवं अन्तोदात्तापि स्यात् इति विषये पुनः प्रश्नः जाता है। एतद् विषये अत्र कैयटः किञ्चित् विचारयति स कथयति आद्यन्तवदेकस्मिन् इति शास्त्रातिदेशे तदुक्तं स्यात् यदा तु अनेन कार्यमात्रम् अर्थात् उदात्तत्वम् असत्येव आदित्वे अन्तत्वे वाति दृश्यते तदा ओकारस्य आदिव्यपदेश भावः कुतस्तदादेशस्य आद्युदात्तत्वं तदा उच्यते उदात्तत्वं च अनियतदेशं पर्यायेण स्यात् कदाचित् पूर्वस्य कदाचित् आदेः कदाचित् अन्तस्य एवं रूपेण अनिष्टस्वर प्रसंग प्राप्ति स्यात्। अतः अत्र सिद्धान्ततया उच्यते एवं तर्हि आद्युदत्त निपातनं करिष्यते अर्थात् अवङ् इति आद्युदात्तस्य निपातनं तत्र क्रियते स्वनिपातन स्वरः प्रकृतिस्वरस्य बाधकः भविष्यति एवमपि तत्र उपदेशिवद् भावः वक्तव्यः। उपदेशिवद् भावः अर्थात् उपदेशे यथा भवति तथैव एतस्य स्वरस्य कल्पना करणीया। यथैव निपातस्वरः प्रकृत्यैव आद्युदात्तः भवति एवमेव अत्र प्रकृतिस्वरस्य बाधकः अत्र एवं समास्वरस्य बाधकः स्यात् तेन गवास्ति गवाक्षि इत्यादि सर्वत्र यत्र बहुव्रीहि समासः तत्र प्रकृतिपूर्वक प्रकृतिस्वरेण तस्य आद्युदात्तः स्यात्। तो एवं एतस्मिन् सूत्रे तत्र शोभनः विचारः अत्र समागतः अत्रै विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।